नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् लघुसिद्धान्तकौमुदीम्। नमः सर्वेभ्यः पुनश्च एकवारं सर्वेषां स्वागतम्। अस्माभिः नमो नमः। नमो नमः। अस्माभिः सुप्रभातम्। शोधनं प्रकरणं सम्यक्तया अधीतं। ततः प्रकरणत्रयं व्याकरणस्य मुख्य अंशः तत्र अचसन्धिप्रकरणं नाम स्वरसन्धिप्रकरणं व्यञ्जनसन्धि हल् सन्धि इति नाम्ना ज्ञायते। यथा प्रत्याहाराणां विचारः अस्माभिः कृतः, प्रत्याहारेषु अच् प्रत्याहारः नाम स्वरः। सर्वेषां स्वराणां विषये ये सन्धिप्रकाराः भवन्ति तेषां सर्वेषां सन्धिप्रकाराणां सम्यक्तया अध्ययनं कृत्वा अस्माभिः ऐ उन् रिल् ए ओङ् ऐ औच् इत्यादि विषये सन्धिप्रकारं समाप्य हल् नाम हयवरट् लण् यमङ्गणनं जभय घडदश् झभगडदश् खपचटत चटतौ कपै शशसर् हल् इत्यादीनां विषये अपि सन्धिप्रकाराः पठिताः हलसन्धिप्रकरणे। तेषां बहवः प्रकाराः आसन्। श्चुत्वसन्धि, ष्टुत्वसन्धि, जष्ट्वसन्धि, छत्वसन्धि इत्यादिकं सर्वं। ततः अधुना सन्धिप्रकरणस्य अन्तिमं प्रकरणं तथा लघुसिद्धान्तकौमुदौ चतुर्थप्रकरणं विसर्गसन्धिप्रकरणम् इति नाम्ना ज्ञायते। विसर्गसम्बन्धिनः केचन नियमाः अत्र पठ्यन्ते। तत्र मुख्यत्वेन के अंशाः अस्माभिः पठनीयाः तेषां विषये अहं किञ्चित् बोधयामि पूर्वमेव। सारांशरूपेण पश्यामः, ततः प्रकरणस्य आरम्भं कुर्मः। अद्य केवलं पीठिका पठ्यते अस्माभिः। विसर्गसन्धिः, विसर्गसन्धेः अद्य अस्मिन् अध्याये के विषयाः सम्मिलिताः तेषां विषये किञ्चित् ज्ञातव्यम्। अध्यायस्य पीठिका अहं वदिष्यामि। ततः मुख्यत्वेन सन्धिप्रकाराः केचित् ऋत्वविसर्गौ इति मुख्यः। रकारादेशः भवति सकारस्य स्थाने। यदि पदान्ते सकारः वर्तते तस्य ऋत्व इति कश्चन आदेशः ससजुषुरुः इति सूत्रेण भवति। ततः तस्य रकारस्य विसर्गः भवति विसर्जनीयस्य सः खरवसानयोर्विसर्जनीयः इत्यनेन। तद् महत्त्वपूर्णं द्वितीयं सूत्रं वर्तते। ततः तस्य विसर्गस्य सकारः अपि भवति विसर्गस्य सः इति आदेशः। तस्मिन् विषये केचन नियमाः सन्ति, अस्माभिः प्रकरणे पठ्यन्ते एव। अस्य रेफस्य विसर्गः तु भवति एव, किन्तु कुत्रचित् केषुचित् स्थानेषु उत्वम् अपि भवति। नाम रकारस्य स्थाने तस्य रेफस्य स्थाने उत्व नाम उकारः अपि भवति। तस्य कृते प्रसिद्धम् उदाहरणमस्ति रामर् अपि। वस्तुतः तत्र रामस् इति शब्द सकारस्य ससजुषुरुः इत्यनेन ऋत्वं भविष्यति चेत् रामर् इति रूपं भविष्यति। ततः रकारस्य तस्य रकारस्य उत्वं भवति राम उ अपि इति। अग्रे पठिष्यते एव। अकारस्य पुनः उकारस्य गुणादेशः रामोऽपि, रामः अपि इति आसीत्, तस्य अन्तिमं रूपं रामोऽपि इति भवति। सः एकः प्रकारः, मुख्यप्रकारः अस्माभिः अत्र पठिष्यते। कुत्रचित् रेफस्य स्थाने यकार आदेशरूपेण भवति। रेफस्य साक्षात् यकारः भवति, कुत्रचित् तस्य यकारस्य लोपः विधीयते। कुत्र कुत्र विधीयते उदाहरणम् एव वदामि। राम
एव, वस्तुतः तत्र रामस् एव इति उदाहरणम् अस्ति। सकारस्य ससजुषुरुः इत्यनेन ऋत्वं भवति। ऋत्वं कृत्वा तस्य रेफस्य स्थाने किं भवति? यकारः भवति। अतोरोरप्लुतादप्लुते हसि च इत्यादिकं तत्र उत्वकरणार्थं सूत्रं वर्तते। ततः अग्रिमाणि सूत्राणि तत्र कानिचन सन्ति। यथा भू भगु अभु अपूर्वस्य योषि इति एकं सूत्रं, तथा हलि सर्वेषाम् इति अपरं सूत्रं, तेन यकारादेशः भवति सूत्रद्वयेन। तस्य यकारस्य पुनः लोपः विधीयते। तस्मिन् विषये पुनः लोपशाकल्यस्य सूत्रं भवद्भिः पठितं, तस्य उपयोगः अत्रापि दृश्यते। ततः तत्र एकम् अपरम् एकं सूत्रं भविष्यति, तस्यापि वयं विचारं करिष्यामः। एतत्तु पीठिका, नावगम्यते तदपि समस्या नास्ति। प्रकरणान्ते भवन्तः अवगमिष्यन्ति कथम् एतत् सर्वम् आसीत् इति। चिन्ता मास्तु। रेफादेशः ससजुषुरुः इत्यनेन उक्तः। तस्य रेफस्य अपि लोपः भवति यदि तस्य अनन्तरम् अपरः रकारः आगच्छति। रेफस्य अग्रे कश्चन रकारः वर्तते चेत् पूर्वरकारस्य लोपः भवति। रोरि इति एकं सूत्रं। पुनर्रमते इति प्रसिद्धम् उदाहरणं। पुनर् इत्यत्र यः रकारः, तस्य अग्रे अपरः रकारः अस्ति इति कृत्वा तस्य पूर्वरकारस्य लोपः भवति इति एकम् उदाहरणं तत्र भविष्यति। अस्मिन् प्रकरणे एका विशिष्ट कन्सेप्ट् वर्तते, विप्रतिषेधः। विप्रतिषेधे परं कार्यं। यदि सूत्राणि युगपत् प्रवर्तन्ते चेत् तत्र कस्य सूत्रस्य प्रवृत्तिर्करणीया? यदि simultaneously, if there are two sutras coming simultaneously, then which one we should do first, and another one, what to do with another one, that will be discussed through विप्रतिषेध। ततः सुलोप इति अन्तिमः प्रकारः अस्य प्रकरणस्य वर्तते। यदा यदा श्लोकलेखनवेलायां यदि सकारस्य लोपः आवश्यकः भवति चेत् सकारस्य लोपः अपि क्रियते। तस्य कृते विशिष्टपूर्णं सूत्रम् अन्ते, अस्य प्रकरणस्य अन्ते भवति, तदपि पठिष्यते। तथा विसर्गसन्धिनः सन्धिप्रकारस्य एते सर्वेपि नियमाः अन्ते अवलोक्यन्ते। तस्य सिंहावलोकनम् इति कृत्वा नाम स्थापितम्। अवलोकनं करिष्यते। एवं पीठिका। एतावता न, इतोपि प्रकाराः वर्तन्ते। अत्र पाणिनीयः कश्चन क्रमः वर्तते। पाणिनिमते एतादृक् आदेशाः भवन्ति। पूर्वं सकारादेशः इति कृत्वा सः वदति। सकारादेशः नाम किं? पुनर् इति अव्ययं पदं, तस्य अन्तः सर्वदा रकारेण भवति। तस्य रकारस्य सकारादेशः भवति इति कश्चन प्रकारः। सूत्ररूपेण वयम् अग्रे पठिष्यामः। उदाहरणरूपेण पुनः पुनर् तत्र इति स्थितिः आसीत्, तस्य रकारस्य विसर्गः भवति पुनः तत्र। ततः स्टेप् वर्तते, अग्रिमं सोपानं वर्तते, पुनस्तत्र विसर्गस्य सकारादेशः भवति। तथैव हरिर् तारयति इति एकं, तस्य विसर्गः भवति रकारस्य, हरिः तारयति। ततः तृतीयं सोपानम् अस्ति हरिस्तारयति, तस्मिन् विषये अग्रे पठिष्यते। द्वितीयं रेफादेशः। तथैव पुनर् इति शब्दः वर्तते। पुनर् इति शब्दस्य अनन्तरं यदि मृदुव्यञ्जनम् अस्ति चेत् तस्य रेफस्य वस्तुतः किमपि आदेशादिकं न भवति, सः तथैव अवशिष्यति इति पाणिनिनियमः। तस्य न विसर्गः भवति न विसर्गस्य सकारादेशः भवति, यथा पूर्वं कृतं।
यदि पदान्ते रकारः अस्ति, रकारात् परं खर प्रत्याहारस्थ कश्चन वर्णः अस्ति चेत् तस्य रकारस्य विसर्गः भवति इति नियमः। किन्तु यदि पदान्ते रकारः वर्तते, रकारात् परं यदि मृदुव्यञ्जनम् अस्ति चेत् तस्य रेफस्य किमपि न भवति इति पाणिनिनियमः। तस्य कृते कोऽपि आदेशः नास्ति इति ज्ञातव्यम्। रेफः रेफरूपेण एव तिष्ठति इति अर्थः। पुनर्गच्छति अथवा हरिर्गच्छति इति एतेव अवशिष्यते। तद् ज्ञातव्यम्, एतद् मुख्यत्वेन ज्ञातव्यम्। किन्तु बहुवारं किं भवति, यदि पदच्छेदः कुर्मः चेत् तत्र लेखनवेलायां पुनर्गच्छति इति न लिखन्ति जनाः, ते लिखन्ति पुनः गच्छति। वस्तुतः रकारस्य विसर्गकरणार्थं तत्र किमपि सूत्रं नास्ति, तद् ज्ञातव्यम्। पुनः गच्छति इति रूपं तु भवति अपि, किन्तु तत्र विशिष्टः नियमः, तद् ज्ञातव्यम्। अस्तु, अग्रिमः प्रकारः उत्वसन्धि। उत्वसन्धि नाम किम्? उकारादेशः तत्र आदेशरूपेण भवति। उदाहरणमस्ति रामः गच्छति। वस्तुतः रामर् गच्छति, तस्य विसर्गः पुनः वस्तुतः सकारस्य रामस् सकारस्य उत्वादेशः भवति। राम उ इति स्थितिः भूत्वा गुणादेशः इत्यादिकं कृत्वा रामो गच्छति, रामोऽपि इति उत्वसन्धिप्रकारः उकारादेशो भूत्वा तत्र गुणादिकं भवति। ततः यकारः, यकारस्य लोपः राम एव अथवा बाला गच्छन्ति इत्यस्मिन् स्थाने तत्र यकारादेशः भवति। सः विशिष्टः प्रकारः अस्माभिः पठिष्यते। जिह्वामूलीयः भवन्तः इमं प्रकारम् अथवा एतं प्रकारं भवन्तः जानन्ति एव। जिह्वामूलीयः नाम अस्माभिः संज्ञाप्रकरणे पठितमेव। अर्धविसर्गसदृशः अख् अख् इति कखाभ्यां प्राक् यः अर्धविसर्गसदृशः भवति तस्य नाम जिह्वामूलीयः। यदि रामः कः इति उदाहरणं यदि आगच्छति चेत् तस्य विसर्गस्य वस्तुतः जिह्वामूलीयः आदेशाः भवन्ति। अस्माभिः सूत्रं पठितं कुप्वोः अपौच इति सूत्रम्। अस्मिन् एव हलसन्धिप्रकरणस्य अन्ते अन्ते कुप्वोः अक् अपौच इति सूत्रम् अस्माभिः पठितं। तेन सूत्रेण एव विसर्गस्य स्थाने जिह्वामूलीयः विसर्गः भवति। यदि अग्रे क ख वर्तते चेत्, यदि अग्रे प फ वर्तते चेत् तत्र उपध्मानीयः विसर्गः तेनैव सूत्रेण भवति। तत् पुनः अत्र सम्यक्तया वयं पठिष्यामः। अग्रिमः प्रकारः लोपः दीर्घश्च। मया पूर्वमेव उक्तं पुनर्रमते इति उदाहरणं। पदान्ते रकारः वर्तते, तस्य रेफस्य लोपः भवति। कदा? रोरि इति सूत्रेण तस्य एकस्य रकारस्य लोपः भवति, पूर्वरकारस्य लोपः भवति। अवशिष्यते पुनः रमते इति। तस्य यस्य रकारस्य लोपः विहितः तस्मात् प्राक् यः स्वरः, ह्रस्वः स्वरः यदि अस्ति तस्य दीर्घादेशः भवति। ड्रलोपे पूर्वस्य दीर्घो नः इति सूत्रं तत्र अधीष्यते। अस्तु, पुनारमते शम्भूराजते इति रूपं भवति, अथवा हरीरम्य इति अपरम् उदाहरणम्। विसर्गस्य विसर्गः एव भवति। तत्र कश्चन विशिष्टाः नियमाः अस्मिन् लघुसिद्धान्तकौमुदौ न सन्ति, किन्तु विशेषत्वेन मया वक्ष्यते। विसर्गस्य, यद्यपि विसर्गस्य पुरतः ककारः भवति, तत्र किं करणीयं भवति? यदि विसर्गस्य पुरतः ककारः वर्तते चेत् जिह्वामूलीयः करणीयः भवति, किन्तु तस्यापि अपवादात्मकः एकः अपरः नियमः। गीताप्रशिक्षणवेलायाम् अयं नियमः अतीव महत्त्वपूर्णः। यदि विसर्गस्य पुरतः क्ष इति वर्णः भवति चेत् तत्र विसर्गस्य अख्
अथवा जिह्वामूलीयः विसर्ग इति उच्चारणं वयं कदापि न कुर्मः। तस्य विसर्गस्य विसर्ग एव स्थापनीयः भवति। अस्तु, तदेकः विशिष्टः नियमः। पुनः अत्र वयम् आधिक्येन पठिष्यामः। अन्तिमः महत्वपूर्णः नियमः अस्ति सत्वशत्वं। नाम किं? विसर्गस्य सकारः, वस्तुतः सकारस्य सकार एव अवशिष्यते इति विशिष्टः नियमः। उदाहरणं यशस् इति शब्दः, यशस्। ततः तस्मात् अनन्तरं यदि काम्यति इत्यादिकं पदम् आगच्छति चेत् तस्य विसर्गस्य अत्र पुनः जिह्वामूलीय विसर्गः न करणीयः। तस्य सकारस्य सकार एव स्थापनीयः इति विशिष्टः नियमः। तथैव सर्पिष् काम्यति इत्यस्मिन् उदाहरणे अपि सर्पिष् इति शकारान्त शब्दः, सः तथैव अवशिष्यते इति विशिष्टः नियमः। अधुना अयं चार्ट् यदि सम्यक्तया दृश्यते चेत् तत्र ज्ञातुं शक्यते एते सर्वेपि विसर्गसन्धिनियमाः न। विसर्गसन्धिनियमाः चत्वारः एव। अन्ये तु साक्षात् सकारस्य रकारस्य आदेशरूपेण विधीयन्ते, अपरे आदेशाः। अस्तु इति कृत्वा सर्वेपि सन्धिप्रकाराः न, विसर्गसन्धिप्रकाराः न इति तात्पर्यम् इति अभिप्रायः। अधुना पश्यन्तु, पाणिनीयक्रमेण कथम् आदेशाः भवन्ति तस्मिन् विषये अहं क्रमाङ्कं दत्वा स्थापयिष्यामि, कथं करणीयाः आदेशाः इति। सर्वप्रथमं विसर्गस्य के आदेशाः भवन्ति तद् अवगच्छामः। तत्र बहूनि सोपानानि वर्तन्ते, किन्तु विसर्गस्य के आदेशाः तद् ज्ञातव्यं प्राथम्येन। विसर्गस्य साक्षात् विसर्जनीयस्य सः इति सूत्रेण तत्र विसर्गस्य सकारः भवति। ततः विसर्गस्य स्थाने जिह्वामूलीय अथवा उपध्मानीय विसर्गः अपि भवति, विकल्पेन भवति इति कश्चन अपरः नियमः। विसर्गस्य साक्षात् जिह्वामूलीयः अथवा उपध्मानीयः अर्धविसर्गसदृशः कर्तुं शक्यते इति द्वितीयः नियमः। विसर्गकरणात् अनन्तरं सकारः अपि भवितुम् अर्हति यदि अग्रे खर् प्रत्ययाः वर्तन्ते। तत्रापि तस्य विसर्गस्य सकारादेशस्य अपवादः एकः, यदि अग्रे खर् प्रत्याहारे कख इति अपि आगच्छति, पफ इति अपि आगच्छति इति कृत्वा यदि अग्रे कख इति अस्ति चेत् तत्र जिह्वामूलीयः विसर्गः, यदि पफ अस्ति चेत् उपध्मानीयः विसर्गः इति तस्यापि अपवादात्मकः, सकारस्य अपवादात्मकम् इदम्। अस्तु, ततः विसर्गस्य विसर्ग एव भवति क्षमक्षामः, यदि विसर्गस्य पुरतः क्ष इति वर्णः भवति। अस्तु, ततः अन्तिमः अस्य मुख्यप्रकारः विसर्गस्य किं भवति? विसर्गस्य सत्व भवति, सकारादेशः भवति, तथा शकारादेशः, सत्वशत्व। उदाहरणं यशस् काम्यति इति एकम् उदाहरणं मया उक्तं। सर्पिष् काम्यति इति अपरं। यशस् काम्यति तथा सर्पिष् काम्यति इति उदाहरणद्वयं सत्वशत्वे। अत्र द्विवचनं मया प्रयुक्तं, यथा वनं वने, सत्वं शत्वं सत्वशत्वे इति ज्ञातव्यम्। अस्तु, अत्र मुख्यत्वेन अयं ज्ञातव्यः अंशः। तत्र अष्टाध्याय्यां किमपि सूत्रं तादृक् न वर्तते येन विसर्गादेशः आदिश्यते चेत् तत्र कथं ज्ञातव्यम् इति प्रश्नः। अत्र वस्तुतः रकारस्य स्थाने विसर्गादेशः भवति, रकारस्य स्थाने विसर्गादेशः, किन्तु अयं रेफः, अयं रकारः कुतः आगच्छति इति चेत् तत्र प्रकारद्वयम्। अयम् अंशः स्मर्तव्यः अंशः वर्तते। रेफस्य स्थाने विसर्गः भवति। तत्र विसर्गसन्धिप्रकरणे रामः
इति रूपं साक्षात् न भवति। रामः, हरिः, गुरुः इति रूपं कदापि विसर्गसहितं न भवति संधि प्रकरणे। तत्र मेन स्टेप या वर्तते रामर् अथवा रामस्, हरिर् अथवा हरिस्, तत् ज्ञातव्यं भवति। तत्र साक्षात् विसर्गः कदापि न आगच्छति, तत्र रकारः भवति एव। किन्तु अयं रकारः कथम् आगच्छति इति कृत्वा तत्र अंशद्वयं ज्ञातव्यं। रेपः तथा ऋत्वम् इति प्रकरणम् अस्माभिः पठितं, ऋत्वप्रकरणम् अधीतं हल्सन्धिप्रकरणे। इतोपि ऋत्वं तु भवति एव अस्मिन् अपि प्रकरणे ससजुषोरुः इति सूत्रेण तत्र ऋत्वम् आदेशरूपेण भवति। उभयोः मध्ये भेदः कः? उभयत्र रकार रकार एव अवशिष्यते। रेफस्यापि रकार अवशिष्यते, ऋत्वम् इति आदेशरूपेण यः विधीयते तस्यापि रकार एव अवशिष्यते। ततः अनन्तरं विसर्गः, विसर्गस्य इमे आदेशाः भवन्ति। किन्तु अयं रेपः तथा ऋत्वम् अनयोः भेदः कः इति चेत् अत्र अंशद्वयं। तत्र केचन ओन्ली 5% शब्दाः वर्तन्ते, तेषां ऋत्वम् अन्ते भवति। रेफादेश ऋत्वं न, रेफः अन्ते भवति, रकारः अन्ते भवति। उदाहरणम् अन्तर्, पुनर्, प्रातर् इतादृशानि अव्ययानि तत्र भवन्ति। ततः हे पितर् इति संबोधनार्थम् इति संबोधनं वर्तते, तस्यापि अन्ते रकारः वर्तते। हे मातर्, ते अपि शब्दाः अत्र इन्क्लूड् करणीया। 5% ओन्ली शब्द यू हैव टू रिमेंबर। I अंतर, पुनर्, प्रातर् एतादृक् अव्ययम् एंडिंग विथ रकार। देन देर आर सम संबोधनम, देर आर सम किं भवति आंग्ल शब्द संबोधनास्य, अस्तु संबोधन एव वदिष्यामि। यदि संबोधनस्य संबोधनपदे यदि रकारः भवति, उदाहरण हे मातर्, हे पितर्, सः पितर् मातर् शब्दः अपि अत्र इन्क्लूड् करणीयः। तत्र रकारः अस्ति इति चिन्तनीयं। तथा मातुर्, मातुर् पितुर् इति पञ्चम्यन्तं षष्ठ्यन्तं रूपम् अपि अत्र इन्क्लूड् करणीयम्। अत्र स्पेस् न्यूनम् अस्ति इति कृत्वा मया किञ्चित् अन्तर्, पुनर्, प्रातर् एवमेव लिखितं। किन्तु संबोधनस्य पितर्, मातर् इति शब्दाः अपि अत्र स्थापयितुं शक्यन्ते। किन्तु ऋत्वविषयकं तत्र 95% शब्दाः साक्षात् ऋत्व इति आदेशत्वेन विधीयन्ते। किन्तु सः ऋत्व आदेशः अपि कुतः आगच्छति इति प्रश्नश्चेत् तत्र सकारात् ऋत्वादेशः भवति इति क्रमः। सकारात् ऋत्वादेशः भवति। ससजुषोरुः इति मुख्यं सूत्रम् अत्र कार्यरतं भविष्यति। सकारस्य ऋत्वादेशः भवति। अधुना यदि ऋत्वादेशः भवति तदा अत्र साक्षात् विसर्गस्य सकारः, विसर्गस्य उपध्मानीय जिह्वामूलीय अथवा विसर्गस्य विसर्गः सत्वशत्व न कर्तुं शक्यते इति कृत्वा विसर्गस्य एते चत्वारः एव प्रकाराः भवन्ति। इतः सकारस्य साक्षात् ऋत्वं भवति। ऋत्व करणानन्तरं तत्र केचन आदेशाः विधीयन्ते। उदाहरणं सकारस्य यदि ऋत्वं भवति, ऋत्वानन्तरं साक्षात् उत्वं भवति, तत्र विसर्गः नागच्छति। उदाहरणं रामस् अपि इति उदाहरणं, रामस् अपि, तस्य रामस् सकारः वर्तते खलु, सकारस्य स्थाने ससजुषोरुः इत्यनेन ऋत्वं भवति, ऋत्वं भवति। ऋत्वानन्तरं तत्र विसर्गः कदापि न करणीयः इति कृत्वा तत्र भवन्तः यदि पश्यन्ति, यदा यदा सन्धि स्प्लिट् भवति तत्र रामस् प्लस् अपि इति लेखितुं शक्यते प्रक्रियादशायां। रामः अपि इति संहितायाः अभावे रूपं भवति।
संहितायां सत्यां तत्र रामोऽपि इति एव रूपं साधु। किञ्चित् क्लेशाय भवति, प्रथमवारं इमं प्रकारमहं वदामि, वयं पठामः। मया एकः कोर्स् सन्धिप्रकरणस्य उपरि स्वीकृतः आसीत्। तत्र केचन नन्दिनीवर्या तथा प्रार्थनावर्या आसीत् वा न जाने, न स्मरामि, किन्तु तत्र मया साक्षात् यत् सरलं वर्तते तदेव पाठितमासीत्। इमं सर्वं प्रकारं मया कदापि तत्र न उक्तं, यतोहि तत्र बहु कन्फ्यूजन् भवति। किन्तु भवन्तः अधुना लघुसिद्धान्तक्रमेण पठन्ति इति कृत्वा अयं प्रकारः बोधनीयः, इयं परम्परा वर्तते इति कृत्वा। अस्तु, सकारस्य साक्षात् ऋत्वं भवति, ऋत्वानन्तरं तत्र किं करणीयम्? उत्वं करणीयम् इति प्रथमः प्रकारः। उत्वं भवति रामोऽपि अथवा रामो गच्छति इति रूपं कर्तुं शक्यते, किन्तु कुत्रचित् स्थलेषु तस्य यकारादेशः अपि भवति। कस्य? सकारस्य ऋत्वं यद् भवति तस्य रकारस्य यकारादेशः भवति। बालाः गच्छन्ति इति प्रसिद्धम् उदाहरणं। बालास् गच्छन्ति, पदान्ते सकारः अस्ति, तस्य सकारस्य स्थाने ऋत्वं भवति। बालार् गच्छन्ति। ततः तस्य ऋकारस्य स्थाने यकारादेशः भवति। बाला य गच्छन्ति, ततः तस्य यकारस्य किं भवति? लोपः भवति। बाला गच्छन्ति इति अन्तिमरूपम् अनेन साध्यते। तस्य कृते सूत्रमस्ति फलि सर्वेषाम् इति एकं सूत्रं। ततः लोपशाकल्यस्य इति सूत्रमपि कुत्रचित् कार्यरतं भवति। लोपशाकल्यस्य फलि सर्वेषां पश्यामः, यथा प्रकरणं पठिष्यामः। एतत्तु कथं क्रमः? अयं क्रमः कथं? सकारस्य ऋत्वस्य उत्वं भवति, अथवा कुत्रचित् ऋत्वस्य यकारादेशः भवति। तत्र कंडीशन्स् वर्तन्ते, कुत्र यत्वं करणीयं, कुत्र उत्वं करणीयं। तत्र साक्षात् विसर्गं प्रति कदापि न गच्छामः, अयं क्रमः एवमेव गच्छति। अस्तु, ततः अपरः एकः प्रकारः, यदि सकारस्य ऋत्वम् अथवा साक्षात् अयं रेफः यः वर्तते तत्सम्बन्धी यदि रकारः अस्ति, तस्य एकम् इतोपि एकं कार्यं वर्तते, तस्य लोपः भवति। उदाहरणं मया उक्तं, पुनर्रमते इति एकम् उदाहरणं। पुनर्रमते, रोरि इति सूत्रेण पूर्वरकारस्य लोपः भवति। अरे बापरे, 10 निमेषाः अवशिष्टाः। ततः यस्य लोपः, रकारस्य लोपः अभूत्, तस्मात् प्राक् यः ह्रस्वः स्वरः आसीत् तस्य दीर्घः भवति। प्रलोपे पूर्वस्य दीर्घो नः इति सूत्रेण। तेन पुनारमते, शम्भूराजते अथवा हरीरम्य इति रूपम् अनेन साध्यते। अस्तु, अधुना क्रमः अवगन्तव्यः। यदि तत्र रकारस्य रेफः कुतः आगतः तस्मिन् विषये ज्ञातव्यं। यदि केवलः रेपः वर्तते, यथा पुनर्, अन्तर्, प्रातर्, अथवा हे मातर्, हे पितर्, अथवा हे मातुर्, क्षम्यतां, मातुर्, पितुर् इति पञ्चम्यन्तं षष्ठ्यन्तं यत् फॉर्म्, तस्य विषये यदि रेपः वर्तते, तस्य रेपस्य विसर्गः कर्तुं शक्यते। ऋत्वप्रकरणम् इतः अग्रे अग्रे एवं गच्छति। एते नियमाः तु ऋत्वविषये, किन्तु रेपसम्बन्धिनी एतानि कार्याणि भवन्ति। रेफस्य विसर्गः भवति, ततः सकारादेश, तस्य विसर्गस्य सकारादेशः, जुह्वामूलीयः, उपध्मानीयः अथवा विसर्गस्य विसर्गः डिपेण्ड् भवति। अग्रे किम् अस्ति तत् तस्य उपरि डिपेण्ड् भवति। अस्तु, चेत् रेपः, रेपस्य विसर्गः, विसर्गस्य सकारादेशः इति प्रथमः क्रमः। द्वितीयः क्रमः, रेपस्य रेफ एव अवशिष्यते। यथा मया उक्तं पुनर्गच्छति, तत्र रकारस्य स्थाने अन्यः आदेशः न भवति, रेपः रेफरूपेण एव तिष्ठति इति पाणिनि नियमः। पुनर्गच्छति,
हरिर्रम्य अथवा हरिर्गच्छति, तत्र यथा रूपम् अस्ति पदान्त रकारः सः रकारः तथैव अवशिष्यते, तत्र आदेशरूपेण किमपि न भवति इति वैशिष्ट्यम्। अस्तु, तृतीयं किं? तृतीयम् एवम् उत्वं भवति, किन्तु उत्वकरणार्थं क्रमः कः? पदान्तसकारः आवश्यकः। सकारस्य ऋत्वं करणीयं, ऋत्वानन्तरं यदि तत्र कण्डीषन्स् तादृक् मैच् भवति चेत् तत्र उत्वं करणीयम् इति तृतीयः नियमः। ततः चतुर्थः किं? सकारस्य ऋत्वं, ऋत्वस्य यकारादेशः, यकारादेशात् लोपः इति चतुर्थः नियमः। ततः अनन्तरं पुनः अत्र आगच्छामः पञ्चमः विसर्गस्य जुह्वामूलीयः अथवा उपध्मानीयः। ततः अयं लोपः तथा दीर्घः प्रकारः वर्तते। सप्तमः विसर्गस्य विसर्गः एव, अष्टमः प्रकारः विसर्गस्य सत्वम् अथवा षत्वं भवति। अनेन क्रमेण ज्ञातव्यं विसर्गसन्धिप्रकरणम् इति पाणिनीयदृष्टिः। अस्तु, अनेन एव क्रमेण वयम् अग्रे अग्रे पठिष्यामः। विसर्गस्य प्रथमः नियमः मया उक्तः, विसर्गस्य सकारादेशः, किन्तु विसर्गः साक्षात् कुतः आगच्छति इति चेत् रकारात् आगच्छति। रकारः अपि रेफः ऋत्वम् इति द्वेधा द्विप्रकारकं, तद् ज्ञातव्यम्। अस्तु, विसर्गस्य सकारादेशः नियमः कथः? पुनर्तत्र अस्य वस्तुतः रकारस्य विसर्गादेशः भवति प्रथमतया, ततः अनन्तरं तस्य सकारः भवति, विसर्गस्य सकारादेशः भवति इति एकः नियमः। विसर्गस्य सकारादेशः नाम अयः विसर्गः तस्य सकारादेशः। तथैव हरिस्तरति सकारस्य ऋत्वं, ऋत्वानन्तरं तस्य विसर्गः, तद् ज्ञातव्यं। हरिस्तरति विसर्गस्य रेफादेशः पुनर्रेफरूपेण एव तिष्ठति। अत्र तु सन्धिप्रकारः न इति लिखितं, नाम किं? रकारः रकाररूपेण एव तिष्ठति, तस्य सन्धिप्रकारः कोऽपि न, रकारस्य स्थाने आदेशादिकं न भवति इति पाणिनिमतं। पुनर्गच्छति तथैव अवशिष्यते, तथैव हरिर्गच्छति। रकारस्य उत्वं मया उदाहरणानि पूर्वमेव उक्तानि। रोः उत्वं नाम रकारस्य उकारः आदेशरूपेण भवति, राम उ अपि, ततः अकार प्लस उकारः उत्वं भवति, गुणः भवति रामोऽपि इति। रकारस्य यत्वं तथा यकारस्य अत्र यकारस्य लोपः इति लेखनीयः। यकारस्य लोपः उदाहरणं किं? राम एव इति उदाहरणम्, अन्तिमं रूपं तस्य। तथा बालाः गच्छन्ति, अन्तिमं रूपं भविष्यति बाला, यकारस्य अपि लोपः भविष्यति, बाला गच्छन्ति इति अन्तिमं रूपं भविष्यति। अत्र लिखन्तु, तत् स्थानं नास्ति इति कृत्वा मया त्यक्तं। जिह्वामूलीयः रामः कः? वस्तुतः तत्र रामः इति रूपं कदापि न, तत्र क्रमः फॉलो कर्तव्यः। रामस् कः, रामर् कः, ततः रामः कः, रकारस्य विसर्गः, ततः अनन्तरं जिह्वामूलीयः विसर्गः करणीयः इति अर्थः। हाँ, प्रष्टव्यः। ते जे विसर्गस्य सकारादेश तुम्ही लिहिले, ते जे उदाहरणं दिली आहेत ना, ती मला जरा म्हणजे पुन्हा एकदा सांगू शकता का? हे बघ, पुनर्तत्र, तर विसर्ग जे पुन्हा तत्र, त्याचं पुनस्तत्र झालं, हे समजलं. दुसरं हरिस्तरती, हरिर तरती हरिही तरती, हे समजलं, पण हरिस्तारयती नाही समजलं. म्हणजे रति तरति इति लेखनीयम् आसीत्, तर एतद् यकारः तत्र आगतः, क्षम्यताम्। अच्छा, मला वाटतं हरिस्तारयती कसं झालं ते नाही कळलं. ठीक, हा ठीक आहे, कदाचित लिख्यते तथैव न चलती, पण मला वाटलं की ह्याच्यात अजून काय चेंज होतं. थँक्यू. सम्यक्, स्थाने गृहीतम्, एतद् भवति स्थाने गृहीतं, कॅच कृतं, थोडंसं समजायला लागलंय ना आता. समीचीनम्। अस्तु, ततः अनन्तरं यदि विसर्गस्य पुरतः ककारः वर्तते, किन्तु विसर्गः कुतः आयाति तद् ज्ञातव्यं।
ती मोठी विसर्गस्य करा. हा तद् ज्ञायते अधुना क्रमेण ज्ञायते. विसर्गात् अनन्तरं यदि ककारः चेत् जिह्वामूलीय, विसर्गात् अनन्तरं यदि पकारः फकारः अस्ति चेत् तत्र उपध्मानीय, तथैव प्रक्रिया तथैव. ततः रेफस्य लोपः भवति, पुनारमति प्रसिद्धम् उदाहरणं मया उक्तं. विसर्गस्य विसर्गः एव, उदाहरणं क्षमक्षाम इति नामनि अपि आगच्छति. सत्त्वशत्वं नाम कुत्रचित् विसर्गस्य सकार एव अवशिष्यते, तथा शकारः अपि अवशिष्यते. उदाहरणं किं, यशस्काम्यति, तस्य विसर्गः, सकारस्य विसर्गः भवति, पुनः विसर्गस्य सकारादेशः भवति. क्रमः वर्तते, सः क्रमः फॉलो करणीयः. अस्तु, अधुना अयं कति निमेषाः अवशिष्टाः? निमेषद्वयम्, इमं बोधयामि. अधुना रुभिन्नः, ऋत्वं रेफः इति प्रकारद्वयं मया उक्तं. तत्र अयं प्रकारः ज्ञातव्यः. ऋत्वभिन्न रेफश्चेत् तत्र के रेफ, मया 5% उक्तं खलु, 5% मध्ये किं किम् इन्क्लूड् भवति तद् ज्ञातव्यम्. अन्यत् सर्वं तु ऋत्वप्रकरणे एव भविष्यति इति ज्ञातव्यं. चेत् रेफ कुत्र कुत्र भवति? पुनर्, अन्तर्, स्वर् इति अव्ययानि वर्तन्ते खलु, तत्र तत्र रेफः साक्षात् भवति. द्वितीयप्रकारः गीर्, पूर् इति शब्दविशेषाः वर्तन्ते, तेषाम् अन्ते रकारः भवति. यत्र कुत्रापि गीः इति शब्दः आयाति तत्र साक्षात् ज्ञातव्यं, तत्र रेफः भवति एव. ततः हे मातर्, हे पितर्, हे भ्रातर्, हे स्वर् इत्यादिकं तत्र भवति. तत्रापि संबोधनान्ते रकारः ज्ञातव्यः. मातुर् इति पंचम्यन्तं षष्ट्यन्तं रूपम्. एतादृक् शब्दविषये साक्षात् रेफान्तात् कार्यं कर्तुं वयं प्रभवामः. तत्र यत्वम् अथवा लोपः इत्यादिकं कार्यं न करणीयं. तत्र उत्वम् इति अपि कार्यं न करणीयम्. उत्वं तथा लोपः कार्यं कुत्र भवति? यदि तत्र ऋत्वं भवति. अत्र तु अयं ऋत्वभिन्न रेफादेशः इत्यादिकम् अत्र वर्तते. उदाहरणं किं ज्ञातव्यम्? इमं सर्वं प्रारम्भरूपं वस्तुतः किं? रकारसहितं प्रारम्भरूपं. वस्तुतः अत्र यत्र कुत्रापि किमपि शब्दं स्वीकर्तुं शक्यते, तस्य प्रारम्भं रूपम् एवमेव भविष्यति. पुनर् अपि रकारसहितं. यदि संहिता भवति चेत् तत्र पुनर् अपि इति सन्धिकार्यं. सन्धि वस्तुतः सन्धि अपि न, किन्तु एवं न. किन्तु यदा संहितायाः अभावः वर्तते, तत्र अभावः वर्तते चेत् विसर्गः आगन्तुं शक्यते. तस्य विषये किञ्चित् बोधयिष्यामि. अन्ये सर्वेपि शब्दाः नाम किम्? एतान् विहाय सर्वेपि शब्दाः